अस्मद्गुरुभ्यो नमः, अस्मत्परमगुरुभ्यो नमः, अस्मत्सर्वगुरुभ्यो नमः, श्रीमते रामानुजाय नमः, अस्मद्गुरुपरम्परायै नमो नमः। श्रीहयग्रीवाय नमः, श्रीगुरुभ्यो नमः, हरिः ॐ। सहस्रशीर्षं देवं सहस्रशीर्षं देवं सहस्रशीर्षं देवं देवं विश्वाक्षं देवं विश्वाक्षं देवं विश्वाक्षं देवं विश्वाक्षं विश्वाक्षं विश्वशम्भुवं विश्वाक्षं विश्वशम्भुवं विश्वाक्षं विश्वशम्भुवं विश्वाक्षं विश्वशम्भुवं सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वन्नारायणं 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 देवमक्षरं परमं प्रभुं देवमक्षरं परमं प्रभुं देवमक्षरं परमं प्रभुं देवमक्षरं परमं प्रभुं विश्वन्नारायणं देवमक्षरं परमं प्रभुं विश्वन्नारायणं देवमक्षरं परमं प्रभुं विश्वन्नारायणं देवमक्षरं परमं प्रभुं विश्वन्नारायणं देवमक्षरं परमं प्रभुं देवमक्षरं देवमक्षरं परमं प्रभुं सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वन्नारायणं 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 देवमक्षरं परमं प्रभुं विश्वतः परमं नित्यं विश्वं विश्वतः परमं नित्यं विश्वं विश्वतः परमं नित्यं विश्वं विश्वतः परमं नित्यं विश्वं। विश्वतः परमं नित्यं विश्वं विश्वं परमं नित्यं विश्वं परमं नित्यं विश्वं नित्यं विमहायमना नित्यं विश्वं विश्वतः परमं नित्यं विश्वं नारायणं हरिं विश्वतः परमं नित्यं विश्वं नारायणं हरिं विश्वतः परमं नित्यं विश्वतः परमं विश्वतः परमं नित्यं विश्वं नारायणं हरिं विश्वतः परमं नित्यं विश्वं नारायणं हरिं विश्वमेवेदं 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 पुरुषः विश्वमेवेदं पुरुषः विश्वमेवेदं पुरुषः विश्वमेवेदं पुरुषः पुरुषस्तद्विश्वं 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 तद्विश्वमुपतिष्ठति तद्विश्वमुपतिष्ठति तद्विश्वमुपजीवति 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 पुरुषस्तद्विश्वमुपजीवति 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 विश्वमेवेदं पुरुषस्तद्विश्व विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति विश्वमेवेदं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति विश्वमेवेदं पुरुषस् विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति विश्वमेवेदं वे क्यों नीचे जाता है? विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति विश्वतः परमं नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति विश्वतः परमं नित्यं विश्वतः परमं नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति विश्वतः परमं नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं प्रभुं विश्वतः परमं नित्यं विश्वं नारायणगुं हरिं। विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम्। विश्वन्नारायणं देवमक्षरं परमं प्रभुम्। विश्वतः परमं नित्यं विश्वन्नारायणगुं हरिम्। विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम्। विश्वन्नारायणं देवमक्षरं परमं प्रभुम्। विश्वतः परमं नित्यं विश्वन्नारायणगुं हरिम्। विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम्। विश्वन्नारायणं देवमक्षरं परमं प्रभुम्। विश्वतः परमं नित्यं विश्वन्नारायणगुं हरिम्। विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति। पतिं विश्वस्यात्मेश्वरम्। पतिं विश्वस्यात्मेश्वरम्। पतिं विश्वस्यात्मेश्वरम्। पतिं विश्वस्यात्मेश्वरम्। आत्मेश्वरगुं शाश्वतम्। आत्मेश्वरगुं शाश्वतम्। आत्मेश्वरगुं शाश्वतम्। शाश्वतगुं शिवमच्युतम्। शाश्वतगुं शिवमच्युतम्। शाश्वतगुं शिवमच्युतम्। शाश्वतगुं शिवमच्युतम्। पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम्। पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम्। पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम्। पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम्। विश्वतः परमं नित्यं विश्वन्नारायणगुं हरिम्। विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति। पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम्। नारायणं महाज्ञेयं विश्वात्मानं। नारायणं महाज्ञेयं विश्वात्मानं। नारायणं नारायणं महाज्ञेयं विश्वात्मानं। नारायणं महाज्ञेयं विश्वात्मानं। नारायणं महाज्ञेयं विश्वात्मानं। नारायणं महाज्ञेयं विश्वात्मानं परायणं। नारायणं महाज्ञेयं विश्वात्मानं परायणं। नारायणं नारायणं। नारायणं महाज्ञेयं विश्वात्मानं परायणं। नारायणं महाज्ञेयं विश्वात्मानं परायणं। पतिं पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम्। नारायणं महाज्ञेयं विश्वात्मानं परायणं। नारायण नारायणपरं ब्रह्मतत्त्वं। नारायणपरं ब्रह्मतत्त्वं। नारायणपरं ब्रह्मतत्त्वं। नारायणपरं ब्रह्मतत्त्वं। नारायणपरं ब्रह्मतत्त्वं नारायणः परः। नारायणपरं ब्रह्मतत्त्वं नारायणः परः। नारायणपरं ब्रह्मतत्त्वं नारायणः परः। नारायणपरं ब्रह्मतत्त्वं नारायणः परः। नारायणं महा नारायणं महाज्ञेयं विश्वात्मानं परायणं। नारायणपरं ब्रह्मतत्त्वं नारायणः परः। नारायणपरो ज्योतिरात्मा। नारायणपरो ज्योतिरात्मा। नारायणपरो ज्योतिरात्मा। नारायणपरो ज्योतिरात्मा। नारायणपरो ज्योतिरात्मा नारायणः परः। नारायणपरो नारायणपरो ज्योतिरात्मा नारायणः परः। नारायणपरो ज्योतिरात्मा नारायणः परः। नारायणपरो ज्योतिरात्मा नारायणः परः। यच्च किञ्चिज्जगत्यस्मिन्। यच्च किञ्चिज्जगत्यस्मिन्। यच्च किञ्चिज्जगत्यस्मिन्। यच्च किञ्चिज्जगत्यस्मिन्। जगत्यस्मिन् जगत्यस्मिन् दृश्यते। जगत्यस्मिन् दृश्यते। जगत्यस्मिन् दृश्यते। जगत्यस्मिन् जगत्यस्मिन् दृश्यते। जगत्यस्मिन् दृश्यते। यच्च किञ्चिज्जगत्यस्मिन् दृश्यते श्रूयतेऽपि वा। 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 नारायणपरं नारायणपरो ज्योतिरात्मा नारायणः परः। यच्च किञ्चिज्जगत्यस्मिन् दृश्यते श्रूयतेऽपि वा। नारायणं महाज्ञेयं विश्वात्मानं परायणं। नारायणपरं ब्रह्म तत्त्वन्नारायण नारायणः परः नारायणपरो नारायण नारायणपरो ज्योतिरात्मा नारायणः परः नारायण यच्च किञ्चिज्जगत्यस्मिन् दृश्यते यच्च किञ्चित् यच्च किञ्चिज्जगत्यस्मिन् दृश्यते श्रूयतेऽपि वा नारायण नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरं ब्रह्म तत्त्वन्नारायणः परः नारायणपरो नारायण नारायणपरो ज्योतिरात्मा नारायणः परः यच्च यच्च किञ्चिज्जगत्यस्मिन् दृश्यते जगत्यस्मिन् यच्च किञ्चिज्जगत्यस्मिन् दृश्यते श्रूयतेऽपि वा सहस्रशीर्षन् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वन्नारायणं देवमक्षरं परमं प्रभुं विश्वतः परमं नित्यं विश्वन्नारायणगुं हरिं विश्वमेवेदं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं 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 महाज्ञेयं विश्वात्मानं परायणं नारायणपरं ब्रह्म तत्त्वन्नारायणः परः नारायणपरो ज्योतिरात्मा नारायणः परः यच्च किञ्चिज्जगत्यस्मिन् दृश्यते श्रूयतेऽपि वा सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वन्नारायणं देवमक्षरं परमं प्रभुं विश्वतः परमं नित्यं विश्वन्नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरं ब्रह्म तत्त्वन्नारायणः परः नारायणपरो ज्योतिरात्मा नारायणः परः यच्च किञ्चिज्जगत्यस्मिन् दृश्यते श्रूयतेऽपि वा। हरिः ॐ। हरिः ॐ।